दिशतु सागर संभवाय विश्वामरेन्द्र पदविभ्रमदान दक्ष मानंद हेतुरधिकं मुर्विद्विषोऽपि ईशन्निषीदतु मयि क्षणमेक्षणार्धम् इन्दीवरोदर सहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेरकस्थितकनीनिकपद्मनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः कालाम्बुदालिललितो रसिकैटभारे धराधरे स्फुरति या तटिदङ्गनेव मातः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः बाह्यन्तरे मुरजितश्रितकौस्तुभेया हारावळीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः प्राप्तं पदप्रथमहत्तकालयत्प्रभावात् माङ्गल्यभाजि मधुमाधनि मन्मदेन मय्यापते तदिममन्धरमीक्षणार्धम् मन्दालसं चकमकरालय कन्यकायाः दद्याध्यानुपवन द्रविणाम्बुदारा मस्मन्यकिञ्चिन विशङ्गसि सौविशन्ने दुष्कर्म घर्ममपनीय चिराय दूरम् नारायण प्रणयनी नयनाम्बुनाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्रा दृष्टा श्रीविष्टपदं फलभं भजन्ते दृष्टिप्रहृष्टकमलोदर दीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः गीर्देवतेति गरुडध्वज सुन्दरीति शाकाम्भरेति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनोकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूच्यै रच्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्टै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नाळीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु सार्धायुधवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्मै कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु काञ्च्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूच्यै नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षी त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासना विधिः सेवकस्य सकलार्धसम्पदः सन्तनोति वचनाङ्गमानसै त्वां मुरारिहृदयेश्वरीं भजे सरसिजनयने सरोजहस्ते धवलराम्पुककन्धमाल्यशोभे भगवती हरिवल्लभे
त्रिभुवनभूतकरी प्रसीद मह्यं दिग्गति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यं दिगस्थिभिकनककुम्भमुखावसृष्टा स्वर्ग्वाहिनी विमलचारुजलाप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनादगृहिणीम् अमृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मामाकिञ्चनानां प्रथमं पात्रमपुत्रिमं दयायाः बिल्वाटवीं सुवर्णवर्णां प्रणमामि लक्ष्मीं कमलासनपाणिनिललाटे लिखित परिरपन्तिमस्य जन्तोः परमानताय मातृङ्गिणीते धनिकद्वारनिवास दुःखदोग्रीं वक्षगृहं जन्मगृहं भवत्याः वक्षस्थलं भर्तगृहं मुरारेः कारुण्यत कल्पय पद्मवासे लीलागृहं मे हृदयारविन्दं स्तुवन्ति ये स्तुतिभिरमोभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतर भाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः कनकधारास्तवं यच्चङ्कराचार्यनिर्मितं त्रिसन्ध्यं य पठेन्नित्यं कुबेरसमो भवेत्।